श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अतः प्रथमोऽध्यायः फर्स्ट चैप्टर फ्रॉम श्लोक 1 मैत्रेय उवाच मनोस्तु शतरूपाय तिस्रकन्याश्च जज्ञिरे प्रसूतिरिति विश्रुताः आकूतिं रुचये प्राजात् अपि भ्रातृमती नृपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः प्रजापतिश्च भगवान् तस्यामजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेण समाधिना यस्तया पुरुषः साक्षात् विष्णुः यज्ञस्वरूपधृक् या स्त्री सा दक्षिणाभूते अंशभूतानपायिनी अनिन्ये स्वगृहं पुत्र्याः पुत्रं विततनोधिषम् स्वयंभुवो मुधा युक्तः जग्राह दक्षिणाम् तां कामयाना भगवान् वाहयजुषां पतिः
भगवान् उवाह यजुषां पतिः तां कामयाना भगवान् उवाह यजुषां पतिः तुष्टायां तोषमापन्नः अजनयद्वादशात्मजा तोषः प्रतोषः सन्तोषः भद्रशान्तिरिडस्पतिः विद्वत्कविर्विभुक्स्वन्नः सुदेवो रोचनो द्विषत् सुशिता नाम ते देवा आसन् स्वायम्भुवान्तरे मरीचिमिश्रा ऋषयः यज्ञसुरगणेश्वरः प्रियव्रतोत्तानपादः अनुपुत्रौ महौजसौ तत्पुत्रपौत्रनप्त्रीणाम् अनुवृत्तं तदन्तरम् देवहूति मदात्तात् कर्दमायात्मजा मनुः तत्सम्बन्धिस्तुतः प्रायम् भवता गततो मम दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छद्यत्कृतः सर्गः त्रिलोक्या विततो महः
कर्दमसिता प्रोक्ता नवब्रह्मर्षि पत्न्यः तासां प्रसूतिः प्रसवम् रोच्यमानं निबोध मे पत्नी मरीचेस्तु कला शुभे कर्दमात्मजा कश्यपं पूर्णिमानं च तयोरापूरितं जगत् पूर्णिमासूत विरजम् पुष्पगं च परन्तप देवकुल्यां हरेः पाद शौचाद्याभूत्सरिद्धिवः अत्रे पत्यनसूयात्री यज्ञे सुयशसः स्तुतान् दत्तं दुर्वाससं सोमम् आत्मेश ब्रह्म संभवा अत्रेर्गृहे सुरश्रेष्ठाः इत्युत्पत्त्यन्त हेतवः किञ्चित् चिकीर्षवो जाता एतदाख्याहि मे गुरो मैत्रेय उवाच ब्रह्मणा नोदितः सृष्टौ
अत्रिः ब्रह्मविदां वरः सह पत्न्या यया वृक्षम् कुलाद्रिं तपसि स्थितः तस्मिन् प्रसूनस्तबक अलाशाशोककानने वार्भिस्रवद्भिरुद्धुष्टे निर्विन्द्याया समन्ततः प्राणायामेन संयम्य मनोवर्षशतं मुनिः अतिष्ठद् एकपादेन निर्द्वन्द्वो निलभोजनः शरणं तं प्रपद्येऽहम् य एव जगदीश्वरः प्रजाम् आत्मसमामह्यम् प्रयच्छतु इति चिन्तयन् प्रयच्छतु इति चिन्तयन् तप्यमानं त्रिभुवनम् प्राणायामेधसाग्निना निर्गतेन मुनेर्मुग्नः समीक्ष्य प्रभवस्त्रयः अप्सरो मुनिगन्धर्व विद्याधरोरगैः कायमान यशसः तदाश्रमपदं ययुः तत्प्रादुर्भाव संयोग
उत्तिष्ठन् एकपारेण ददर्श विबुदर्शभ प्रणम्य दण्डवद्भूमौ उपतस्ते अर्हणाञ्जलिः दृशहंस सुपर्णस्थान् स्वै स्वै चिह्नैश्च चिह्नितान् कृपावलोकेन हसत् वदनेनोपलम्भितान् तद्रोचिषा प्रतिहते नील्यमुनिरक्षिणी कृपावलोकेन हसत् वदनेनोपलम्भितान् एतस्तत्प्रवणं युञ्जन् नस्तावीत् संहताञ्जलिः दक्ष्णया सूक्तया वाचा सर्वलोकगरीयसः अत्रिरुवाच विश्वोद्भवस्थितिलयेषु विभज्यमानैः मायागुणैरनुयुगं विगृहीतदेहाः ब्रह्म विष्णु गिरिशा प्रणतोऽस्म्यहं वः तेभ्यः क एव भवता स इहोपहूतः
भगवान् विबुधः प्रधानः कृतः प्रजननाय कथं नु यूयम् अत्रागतास्तनुभृता मनसोऽपि दूरा प्रसीदत महानिह विस्मयो मे मैत्रेय उवाच इति तस्य वचः श्रुत्वा यस्ते विबुधर्षभाः प्रत्याहुश्लक्ष्णया वाचा रहस्यतं ऋषिं प्रभो अरगे नमः